श्रीतारारक्षास्तोत्रम् तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ते जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवे त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिं तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ते जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवे त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिं तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां
तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ति जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवे त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिं तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ति जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवे त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिं तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ति जपे स्तोत्रं त्वदीयकं
विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवी त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिं तारां करालवदनां नीलिं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवी बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ति जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवी त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिं तारां करालवदनां नीलिं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवी बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ति जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवी त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा
भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिम् तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ते जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवे त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिम् तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ते जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवे त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिम् तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं
संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ति जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवे त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिं तारां करालवदनां नीलीं नीलसरोरुहां भयत्रात्रीं कृपामूर्तिं नमामि भयहारिणीं कालातीतां कलारूपां तारिणीं तारणप्रियं संसारदुःखहरणीं भजामि भक्तवत्सलां स्मरणात् सर्वदोषाग्निं दृष्टिमात्रेण सिद्धिदां तारिणीं सर्वमङ्गल्यां शरणागतवत्सलां नमो नमस्ते तारायै त्रैलोक्यत्राणकारिण्यै दुःस्वप्ननाशिनीं देवीं नमामि सर्वदुःखहन्त्रीं विद्यां देहि महादेवे बुद्धिं मे च प्रकाशय सर्वसङ्कटनाशाय मां पालय भयात् सदा ग्रहपीडाः विनश्यन्ति जपे स्तोत्रं त्वदीयकं विपत्तिर्न च जायेत यस्य त्वं रक्षणाय वै तारकेश्वरि मे देवे त्वं मे सर्वार्थदायिनी त्वद्गुणैः पूजिता नित्यं रक्ष मां सकलापदः दुष्टग्रहाणां सन्तापं नाशय त्वं कृपां कुरु क्लेशशोकादिभिर्मुक्तं कुरु मां तव तेजसा त्वं मम माता तारायै त्वं मम जीवनं सदा भक्तिं मे देहि सततं रक्ष मां सकलत्रयात् स्तोत्रमेतत्तारा देवी यः पठेत् श्रद्धया नरः सर्वदुःखविनिर्मुक्तः स याति परमां गतिं श्रीतारारक्षास्तोत्रं श्रीतारादेव्यार्पणमस्तु।